नमो नमः। अभिज्ञानशाकुन्तलं कालिदासः प्रसिद्धं नाटकमस्ति। एतत् संस्कृतभाषायाः सप्तमहानाटकमध्ये प्रमुखं नाटकं भवति। अस्य नाटकस्य मुख्यः विषयः राजर्षिः दुष्यन्तः च कन्या शकुन्तला च तयोः प्रेमकथा, तद्विवाहः, तदनन्तरम् उत्पन्नः समस्याः च कथायां वर्णयन्ते। शकुन्तला अप्सरसः मेनकायाः पुत्री आसीत्। तस्याः पितुः नाम विश्वामित्रः आसीत्। कण्वः च तस्याः पालयिता पिता आसीत्। सा पालयितुः पितुः कण्वमुनेः आश्रमे वसति स्म। कण्वस्य तस्याम् अत्यधिकः स्नेहः आसीत्। पुत्र्याः शकुन्तलायाः पालने सः सर्वदा दत्तावधानः आसीत्। कालेन शकुन्तला युवती जाता। तस्याः विवाहस्य कृते पितुः कण्वस्य महती चिन्ता अभवत्। एकदा सः दुहितुः शकुन्तलायाः विघ्नानां विनाशाय सोमतीर्थं प्रति गतवान्। तदानीम् एव राज्ञः दुष्यन्तस्य मृगयाविहारः कल्पितः अभवत्। वने विचरतः मृगम् अनुसरतः च दुष्यन्तस्य यदा महाव्रतिनः कण्वस्य आश्रमे प्रवेशः अभवत् तदा मुनिकुमाराः आश्रममृगाणां वधं निषिद्धवन्तः। ततः राजा दुष्यन्तः राजोचितानि उपकरणानि त्यक्त्वा पदभ्याम् एव आश्रमं गतवान्। तत्र सखीभिः सह वृक्षान् सिञ्चन्त्या शकुन्तलया सह नृपतेः दुष्यन्तस्य साक्षात्कारः अभवत्। दर्शनमात्रेण उभयोः परस्परम् अनुरागः सञ्जातः। अतः तदानीं दुष्यन्तः शकुन्तलां गान्धर्वविधिना परिणीतवान्। पितुः अनुपस्थितौ एतादृश्याः घटनायाः कारणेन सा चिन्ताग्रस्ता आसीत्। अपि च राज्ञः दुष्यन्तस्य अनुरागे लीना आसीत्। तस्मिन् अवसरे एकदा दुर्वासः ऋषिः कण्वस्य आश्रमम् आगतवान्। दुष्यन्तं ध्यायन्ती शकुन्तला दुर्वासा सह आह्वानं न श्रुतवती। क्रोधेन दुर्वासः शकुन्तलाम् अभिशप्तवान्। यस्य ध्याने त्वं मग्ना असि सः त्वां विस्मरिष्यति इति तीर्थात् आगत्य कण्वः सर्वं वृत्तान्तं ज्ञातवान्। मुनिकुमाराभ्यां सारङ्गरवः सारवताभ्यां गौतम्या च सह कण्वः शकुन्तलां तस्याः पत्युः चक्रवर्तिनः दुष्यन्तस्य राजभवनं प्रेषितवान्। शापवशात् गान्धर्वविवाहविषये दुष्यन्तस्य विस्मरणं जातं। दुष्यन्तेन प्रदत्ता मुद्रिका अपि मार्गे नद्याः जले अपतत्। अतः प्रमाणस्य अभावात् दुष्यन्तः पत्नीरूपेण शकुन्तलां नैव अङ्गीकृतवान्। एतेन वृत्तान्तेन शकुन्तला विषादग्रस्ता अभवत्। किन्तु कण्वाश्रमं न प्रत्यागतवती। मातुः मेनकायाः साहाय्येन सा महामुनेः मारीचस्य आश्रमं प्राप्तवती। तत्र च सा चक्रवर्ती लक्षण उपेतं भरतनाम्नां पुत्रं प्रसूतवती।
एकदा देवासुरयोः सङ्ग्रामे मध्वतः साहाय्यार्थं दुष्यन्तः इन्द्रलोकं गतवान्। ततः प्रति आगमनकाले दुष्यन्तेन सह शिशोः भरतस्य साक्षात्कारः अभवत्। सः तदानीम् उद्दाम्नः कस्यचित् सिंहशावकस्य मुखे हस्तं निक्षिप्य दन्तान् गणयन् आसीत्। तस्य शिशोः निर्भीकतया प्रभावितः दुष्यन्तः तस्य परिचयं जिज्ञासितवान्। तस्य मातुः शकुन्तलायाः प्रत्यभिज्ञात् परं भरतं स्वपुत्रं ज्ञात्वा सः क्षमायाचनपूर्वकं तं शकुन्तलां च सहर्षं स्वीकृतवान्। अस्तु।